वात्सल्यात् अभयप्रदानसमयात् आर्तार्तिनिर्वापणात् औदार्यात् अघशोषणात् अगणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन् साक्षिणः। प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयन् आर्तत्राणपरायणः स भगवान् नारायणो।